नमस्सर्वेभ्यः सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे ध्रुवाविधिः नाम 32तम अध्यायं शृणुमः। ध्रुवासज्ञानि यानि स्युर्नारदप्रमुखैर्द्विजैः गीताङ्गानीह सर्वाणि विनियुक्तान्यनेकशः या ऋचः पाणिका गाथा सप्तरूपाङ्गमेव च सप्तरूपप्रमाणं हि तद्ध्रुवेत्यभिसज्ञितम् एभ्यस्त्वङ्गान्यथोद्धृत्य नानाच्छन्दः कृतानि तु ध्रुवात्वं यानि गच्छन्ति तानि वक्ष्याम्यहं द्विजाः। मुखं प्रतिमुखं चैव वैहायसिकमेव च स्थितप्रवृत्ते वज्रं च सन्धिः संहरणं तथा प्रस्वारो माशखातः स्यात् उपवर्तनमेव च उपपादः प्रवेणी च चतुरश्रं सशीर्षकं सम्पिष्टं मन्दाहरणं माहाजनिकमेव च ध्रुवाणामङ्गसज्ञानि पञ्चानामपि नित्यशः एकवस्तु ध्रुवाज्ञेया द्विवस्तु परिगीतिका त्रिवस्तु मद्रगं ज्ञेयं चतुर्वस्तु चतुष्पदा ध्रुवा वर्णा ह्यलङ्कारा यतयः पाणयोलयाः ध्रुवमन्योन्यसम्बद्धा यस्मात् तस्मात् ध्रुवा स्मृता ध्रुवास्तु पञ्चविज्ञेया नानासंस्थानसंश्रयाः एतासां सम्प्रवक्ष्यामि सप्तरूपाङ्गकल्पनम् उपवृत्तं प्रवृत्तं च प्रावेशिक्यां प्रकीर्त्यते वज्रं च शीर्षकं चैव शीर्षिकायां विनिर्दिशेत् प्रस्वारो माशखोतश्च माहाजनिकमेव च प्रवेणीह्युपपातश्च अड्डितायामथापि च मुखप्रतिमुखोपेता ह्यवकृष्टा विधीयते वैहायसान्दाहरणे स्थितायां सम्प्रकीर्तिते संहारश्चतुरश्रश्च खञ्जके नर्कुटे तथा सन्धिः प्रस्वारसंयुक्तस्त्वन्दरायां स्मृतस्तथा यान्यङ्गानि कलाश्चैव गीतकान्तर्गतानि तु तानि छन्दोगतैर्वृत्तैर्विभाव्यन्ते ध्रुवास्वथा त्र्यश्रश्च चतुरश्रश्च तालः कार्यो ध्रुवात्मकः षट्कलोष्टकलश्चैव यस्तु पूर्वं प्रकीर्तितः सर्वेषामेष गीतानां यान्यङ्गानि स्मृतान्यथा तेषां वृत्तविधौ कार्य एकको विवधोऽथवा एककं तु विदार्येका तेजोभे विवध स्मृतः षट्परं त्रिवरं वापि विदार्यावृत्तमिष्यते पदवर्णसमाप्तिस्तु विदारीत्यभिसज्ञिता एतेषां चापि वक्ष्यामि विधिं प्रकृतिसम्भवं ज्येष्ठानां वृत्तसंयुक्तं कुर्यादादौ तथैव च विवधं चैव मध्यानां नीचानामेककं तथा त्रिस्रं वा चतुरस्रं वा योगं ज्ञात्वा प्रयोगजं तेन प्रमाणयोगेन ध्रुवा कार्यावसानिकी गायत्र्याश्चादिशक्वर्या अन्तरेया व्यवस्थिताः तेन पादप्रमाणेन ध्रुवा कार्यावसानिकी शक्वर्याश्चाभिकृत्याश्च येन्दरे चावसानिकी तेषां मात्रार्थविहिता ध्रुवा पादमयी स्मृता
यतिश्चन्दो विधानेन गुरुलघ्वक्षरान्वितः कार्यो मात्रा प्रमाणेन ध्रुवापादोऽवसानिकः मध्यमोत्तमयोः कार्या चतुरश्रावसानिकी मध्याधमानां कर्तव्या त्रिश्रा चैवावसानिकी अथ पूर्णपदीया तु तस्यावृत्तं प्रवेशजं तत्रेष्टवृत्तप्रामाण्यात् ध्रुवा कार्यावसानिकी ध्रुवास्तु पञ्चविज्ञेया नानावृत्तसमुद्भवाः यथा स्थानरसोपेता ह्युत्तमाधममध्यमाः कनीयसीग्रहा काचित् सन्निपातग्रहा परा तथाकाशग्रहा काचित् त्रिविधा तु ध्रुवा स्मृता प्रावेशिकी तु प्रथमा द्वितीया क्षेपिकी स्मृता प्रासादिकी तृतीया च चतुर्थी चान्तरा ध्रुवा नैष्क्रामिकी च विज्ञेया पञ्चमी च ध्रुवा बुधैः आसामेव प्रवक्ष्यामि छन्दोवृत्तसमन्वितं गान्धर्वं यन्मया प्रोक्तं स्वरतालपदात्मकं पदं तस्य भवेद्वस्तु स्वरतालानुभावकं यत्स्यादक्षरसम्बद्धं तत्सर्वं पदसज्ञितं निबद्धं चानिबद्धं च तत्पदं द्विविधं स्मृतम् अतालं च सतालं च द्विप्रकारं तदुच्यते सतालं च ध्रुवार्थेषु निबद्धं सर्वसाधकं यत्तु वाकरणोपेतं सर्वादुद्यानुरञ्जकम् अतालम् अनिबद्धं च पदं तज्ञेयमत्र तु नियदाक्षरसम्बद्धं छन्दो यदि समन्वितं निबद्धं तु पदं ज्ञेयं सतालपतनाक्षरं स्वच्छन्द यदि मात्रं तु तथा चानियताक्षरम् अनिबद्धं पदं ज्ञेयम् अतालपतनाक्षरम् अनिबद्धाक्षराणि स्युत् यान्यजातिकृतानि तु आदूद्यकरणैस्तेषां विधानमभिनिर्मितम् अपदान्यनिबद्धानि तालेन रहितानि तु आदूद्येषु नियुक्तानि तानि तानि तु रञ्जयेत् यानि चैव निबद्धानि छन्दोवृत्तविधानतः ध्रुवारूपाणि पूर्वाणि तानि वक्ष्यामि तत्त्वतः अत्युक्तं च प्रतिष्ठं च मध्यं गायत्रमेव च एतास्थितावकृष्टास्तु त्रिश्राज्ञेयास्तु जातयः उष्णिक्त्वनुष्टु बृहति पङ्क्तिश्चेतीह जातयः एताः प्रासादिकीनां तु त्रिश्राज्ञेया यथाक्रमम् अनुष्टु बृहती चैव जगत्यथ विलम्बिता धृता च चपला चैव उद्गता कृतिरेव च ध्रुवाणां जातयो ह्येता प्रयोगेषु प्रकीर्तिता प्रावेशिकीनां जातिस्तु चोद्धतानां निबोधत पङ्क्तिस्त्रिष्टुः च जगति तथादिजगति पुनः शक्वरी चेति निर्दिष्टा उद्धतानां तु जातयः सर्वासामेव जातीनां त्रिविधं वृत्तमुच्यते गुरुप्रायं लघुप्रायं गुरुलघ्वक्षरं तथा गुरुप्रायावकृष्टा स्यात् गुरुलघ्वक्षरप्राया शेषः कार्या ध्रुवास्ततः वृत्तान्योजः कृतानि स्युर्मुखे यानि भवन्ति हि तानि द्रुतासु योज्यानि लघुयुग्मकृतानि तु यानि चाल्पाक्षराणि स्युत् अल्पच्छन्दः कृतानि तु तानि स्थितावकृष्टासु कार्याह्याक्षेपिकीषु च गुर्वादिस्तु स्थिता कार्या लघ्वादिस्तु द्रुता भवेत् यान्योज युग्मछन्दांसि ज्ञेया साक्षेपिकी तथा लघुयुग्मकृता या स्यात् स्थिता साक्षेपिकी भवेत् विषमाल्पाक्षरा वापि पादायेऽर्थवशानुगाः वर्णैः प्रकृष्टैस्तेषां तु
शम्यां तालेन योजयेत् जातीनां त्वथ सर्वासां छन्दोवृत्तनिदर्शनं स्थानप्रमाणसंज्ञाभिर्गततो मे निबोधत गुरुर्गाधांशको यस्याः सर्वपादेषु दृश्यते श्रीरिति ख्यातनामा सा कीर्तिता प्रथमा ध्रुवा देवं शर्वम् ईशं वन्दे यत्पदं मध्यतस्याल्लघु सात्तडित् शङ्करः शूलभृत्पादु मां लोककृत् लघु स्यात् पदादौ त्रिकेया धृतिः सा उमेशः सुरेन्द्रः तवायुर्ददातु लघुनी गुरुचेद्रजनी खलु सा अधिकं विरहे मदनो दहति मध्येत्युक्ते च विज्ञेया एता वै गीतजातयः प्रतिष्ठासु प्रतिष्ठाभ्यां भूयो वक्ष्यामि लक्षणम् द्वितीयं लघु सर्वत्र चतुर्णां यत्र दृश्यते सा प्रतिष्ठा बुधिर्ज्ञेया सुप्रतिष्ठा द्वयेन च शोषयन्नङ्गकानि ऊतिवातः पुष्पवाही ईदृशक उत्सुकिता अर्चति मां हंसवधूः लघुनी प्राग्गुरुनी द्वे यदि पादे भ्रमरी सा वनखण्डेति मत्तः वनहस्ते परिखिन्नः लघुर्गुरुः सदा पदे भवेत्तु याजया हि सा हिमाहते वनान्तरे अयं गजः प्रविष्टः चतुर्णां यत्र पादानां तृतीयं च भवेल्लघु विज्ञेया सुप्रयोगज्ञैर्विजया नाम नामतः मयूरा नृत्यन्तः मेघागमे सम्मत्ताः पादे पादे स्युस्सर्चे वैदीर्घाः वृत्तेऽस्मिन् दृष्टा विद्युद्भ्रान्ता सा एते गर्जन्तो लोकं छादयन्तः तोयं मुञ्चन्तो मेघा सम्प्राप्ताः आद्यपरे द्वे यत्र तु ह्रस्वे सा खलु नाम्ना भूतलतन्वी मेघनिरुद्धं प्रेक्ष्य चन्द्रं शोचति तारा अश्रुक्लिन्ना यदि च गुरुः पदनिधने भवति हि सा कमलमुखी पवनहतः सलिलखनः भ्रमति नभस्यधिकरयः आद्यमध्यगौ सान्तगौ तथा यत्र वै गुरुः सा हि वा गुरा मेघरुद्धो नष्टज्योत्स्नः नित्यनिष्प्रभ एष चन्द्रः द्वितीयं नैधनं चैव चतुर्थं च गुरुर्यदा सुप्रतिष्ठा कृते पादे शिखाज्ञेया तु सा तदा बलाहकैः प्रगर्जिते नभः समन्तात् पूर्णमेव लघुनी त्वादौ चरणे यस्याः गदिता नाम्ना खनपङ्क्तिः सा तडित्संक्षुब्धं रवसम्बद्धं जलधाराभिरुदतीवाभ्रम् एतास्तु जातयो ज्ञेया सुप्रतिष्ठा ध्रुवा स्वधा इति भारतीये नाट्यशास्त्रे
ध्रुवावितिः नाम 32तम अध्यायस्य प्रथमभागः समाप्तः। धन्यवादः।